अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सर्वेभ्यो नमांसि। महाकाव्यव्याख्यानमालायाः अद्य दिवसीयोपाख्याने भवतां समेषां स्वागतम्। सम्प्रति महाकविकालिदासविरचितस्य कुमारसम्भवमहाकाव्यस्य द्वितीये सर्गे पञ्चमातु श्लोकादारभ्य सप्तमश्लोकपर्यन्तं त्रयः श्लोकाः व्याख्यायन्ते। तत्र पञ्चमश्लोकः यदमोघमपामन्तरुक्तं बीजमजत्वया अतश्चराचरं विश्वं प्रभवस्तस्य गीयसे इति। तत्र अधश्चराचरं विश्वं प्रभवस्तस्य गीयते इति पाठः स्यात्, इति पाठः भवेत् इति प्रकाशिकाकाराः विवरणकाराश्चाहुः। मल्लिनाथस्तु अतश्चराचरं विश्वं प्रभवस्तस्य गीयसे इति पाठमेव स्वीकृत्य व्याख्याञ्चकार इति विशेषः। अस्तु, सम्प्रति देवताभिः ब्रह्मणस्तुतिः प्रस्तूयते। तत्र नमोस्त्वमूर्तये तुभ्यं प्राक्सृष्टेः केवलात्मने इत्यारभ्य ब्रह्मणस्तुतिः देवताभिः प्रस्तुता। तत्र द्वितीयं पद्यमिदं हे अज इत्यनेन जन्मरहितः इति ज्ञायते। यस्माद्धेतोः जन्मरहितः तस्मादेव नाशहेतोऽपि जातस्य हि ध्रुवो मृत्युः। यद्यज्जायते तत्तन्म्रियते, यन्न जायते तन्न म्रियते इत्यभिप्रायः। तस्मात् ब्रह्मणः नित्यत्वम्। हे अज, त्वया अपाम् अन्तः, अपां जलानाम्, अन्तः मध्ये इत्यर्थः। जलमध्ये यद् बीजम् उक्तं, यद्धि खलु बीजम् उक्तं दत्तम् इत्यर्थः। कीदृशं तद्बीजम्? अमोघम्, सार्थकम् इत्यर्थः। मोघः व्यर्थः, अमोघम् अव्यर्थः, अर्थात् सार्थकः। सार्थकं यद्बीजम् उक्तं दत्तं त्वया अतः, अस्मात्, अनेन विश्वम्, अधः विश्वं, सर्वमपीदं चराचरं विश्वं, तस्य प्रभावः, तस्यैव प्रभावः इति ज्ञेयम् इत्यर्थः। अन्तर्भागे यद् बीजं वीर्यं निषिक्तं चराचरम् अधो दृश्यमानं विश्वं, तस्य प्रभावः, तस्यैव तवैव बीजस्य अयं प्रभावः। इयं सकला अपि सृष्टिः तवैव बीजात् सम्भूता इति अभिप्रायः। अत एव उक्तम् अमोघं बीजमिति, सफलम् इत्यर्थः। अपि च अत्र अप एव ससर्जादौ तासु वीर्यमवासृजत् तदण्डमभवद्धैमं सहस्रांशु समप्रभम् इति सृष्टिप्रक्रिया कथिता मनुना। अपां सृष्टिः आदौ अभूत्, तासु अप्सु स्वीयं वीर्यं भगवान् आदिदेवः ब्रह्मा अवासृजत्, अदापयत्। तेन हैमं, हेममयम् अण्डमभवत्। तस्माद् अण्डात् सर्वमिदं विश्वम् अजायत इति सृष्टिप्रक्रिया कथ्यते। इमां सृष्टिप्रक्रियाम् अनेन श्लोकेन कालिदासः प्रतिपादयति। अस्तु, तावत् तादृशाय ब्रह्मणे नमः इत्यर्थः। अग्रे सरामः। षष्ठः श्लोकः तिसृभिस्त्वमवस्थाभिः महिमानमुदीरयन् प्रलयस्थितिसर्गाणाम् एकः कारणतां गतः। त्वम् एकः, अद्वितीयः इत्यर्थः। प्रलयस्थितिसर्गाणां कारणतां गतः। प्रलयस्थितिसर्गाणां सृष्टिस्थितिलयानां कार्याणाम् अथवा कार्यविशेषाणां कारणतां गतः। सृष्टिर्भवति सोऽपि व्यापारः, स्थितिर्भवति स च व्यापारः, प्रलयश्च यो भवति सोऽपि व्यापारः। तेषां व्यापारत्वादेव तेषां कार्यत्वमपि सिद्ध्यति। यदि ते
यदि सृष्टिस्थितिलयाः कार्याणि तर्हि अवश्यमेव तैः केनचित् कारणेन भवितव्यं। किं वा तत् कारणम् इति चेत् ब्रह्म एव कारणम् अत्र। अत एव उक्तं त्वम् एकः प्रलयस्थितिसर्गाणां कारणतां गतः। त्वमेकाकी एव, त्वमेव सृष्टिस्थितिलयानां कारणकर्ता असि इत्यर्थः। किन्तु स्थितिप्रलयौ तावत् विष्णुरुद्रयोः दत्तं खलु। महाविष्णुः स्थितिकर्ता, महादेवः प्रलयकर्ता इति खलु प्रसिद्धः इति चेत् सत्यं। किन्तु अत्र एतावान् विशेषः अवगन्तव्यः। यद्यपि परब्रह्म एकमेव वस्तु सत्यं विद्यते, तदेव सत्वरजस्तमो गुणैः ब्रह्मा विष्णु रुद्र इत्याख्यैः ज्ञायते। एवमेव सृष्टिः प्रवर्तते। अत्र स्तुतिः न तु ब्रह्मणः अर्थात् चतुर्मुखब्रह्मणः स्तुतिरिव भासते, किन्तु कः खलु स्तुत्यः? किं वा स्तुत्यं लोके इति चेत् परब्रह्ममात्रं स्तुत्यम्। अन्यत् सर्वमपि स्तुतेः अयोग्यमेव भवति। तस्मात् यत् खलु स्तुत्यं, स्तुतियोग्यं यद्विद्यते तत्तु परञ्ज्योतिः परब्रह्म एव। तदेव कालिदासेनापि अत्र स्तूयते। अत एव तेन कथितं तिसृभिः अवस्थाभिः। तिसृभिः अवस्थाभिः महिमानम् उदीरयन् त्वम् एकः प्रलयस्थितिसर्गाणां कारणतां गतः। कथं वा त्वं कारणताम् अप्राप्नोत् इति चेत् तिसृभिः अवस्थाभिः। अवस्थाः हरिहरहिरण्यगर्भस्वरूपाः अवस्थाविशेषाः अर्थात् ब्रह्मा विष्णुमहेश्वराः इत्याख्याः ब्रह्मणः परब्रह्मणः अवस्थाविशेषाः सन्ति। येभिः अथवा आभिः अवस्थाभिः अवस्थाविशेषैः कारणतां गतः। तिसृभिः अवस्थाभिः महिमानमुदीरयन् स्वीयं माहात्म्यमपि प्रकटयन् इत्यर्थः। इदं खलु भगवतः तावत् महिमा, यत् एकमेव वस्तु त्रैविध्यमाप्नोति, बहुत्वमाप्नोति। इदमेव तावत् तस्य माहात्म्यम् इति अभिप्रायः। इदमेव माहात्म्यम् अत्र स्तूयते इत्यपि अवगन्तव्यम्। किञ्च रुद्रो वा भवतु, विष्णुर्वा भवतु, लोकपितामहो वा भवतु, तेषां समेषामपि स्तुतिकरणे तत्पूर्वावस्थायां यत् खलु परञ्ज्योतिः प्रकाशते, यत् खलु परब्रह्म विद्यते, तत्परब्रह्मैव स्तूयते, तत्परञ्ज्योतिरेव कथ्यते इत्येव अवगन्तव्यम्। तस्मात् नास्ति अत्र कापि विप्रतिपत्तिः। यत् साक्षात् ब्रह्मलोकम् इति तु तैः कथितं, धाम स्वायम्भुवं ययुः इति प्रथमेन श्लोकेन उक्तं कालिदासेन, तत्तु आस्तां सत्यमेव। ब्रह्माणं स्वयम्भुवं चतुर्मुखं द्रष्टुं सर्वे देवाः समागताः इति यद्यपि सत्यं, तथापि स्तुतिः तावत् आन्तरङ्गिको व्यापारः। दर्शनं विना, आन्तरङ्गिकं दर्शनं विना स्तुतिर्न भवति। यदि दर्शनं विना कापि स्तुतिः सम्भवति चेत् तर्हि सा स्तुतिः केवलं चाटूक्तिः, न तु स्तुतिः। स्तुतौ तावत् किं प्रयोजकं, लक्ष्यतावच्छेदकं किम् इति चेत् स्तुतौ तावत् लक्ष्यतावच्छेदकं तु अन्तरङ्गं दर्शनमेव। अन्तरङ्गे यदि तद् दृश्यते, तदनुभूयते, तर्हि तस्य स्तुतेः प्रामाणिकत्वं भवति इति अभिप्रायः। अतः ये खलु देवाः ब्रह्मलोकम् अगच्छन् चतुर्मुखं ब्रह्माणं द्रष्टुं प्रणन्तुम् अगच्छन्, ते तावत् ब्रह्माणं दृष्ट्वा चतुर्मुखब्रह्मणः प्राग् विद्यमानं तस्मादपि
उपरि विद्यमानं प्रकाशमानं यत् खलु परञ्ज्योतिः परब्रह्म सत्यं ज्ञानमनन्तम् इत्यादिभिः वाक्यैः पदैः ज्ञायमानं यत् तत्त्वं विद्यते तदेव तत्त्वम् आदौ स्तुवन्ति। तामेव स्तुतिम् अत्र कालिदासः निबध्नाति इति अवगन्तव्यम्। अस्तु तावत् अग्रे सरामः। स्त्रीपुंसावात्मभागौ ते भिन्नमूर्तेस्य सृक्षया प्रसूतिभाजः सर्गस्य तावेव पितरौ स्मृतौ। सिसृक्षया स्रष्टुम् इच्छा सिसृक्षा तया स्रष्टुम् इच्छया इत्यर्थः। सिसृक्षया भिन्नमूर्तेः ते भवान् खलु प्रकृतिपुरुषात्मना द्विधा कृता मूर्तिः तस्मात् भिन्नमूर्तिः। प्रधानपुरुषभेदेन द्वैविध्यं भगवतो मूर्तेः विद्यते तस्मात् भिन्नमूर्तेः ते तव आत्मभागौ स्त्रीपुंसौ। स्त्री च पुमांश्च इति ये खलु स्त्रियः पुमांसश्च विद्यन्ते तत्तावत् परब्रह्मणः परमपुरुषस्यैव मूर्तिद्वयं विद्यते, आत्मभागद्वयं विद्यते, तस्यैव भागद्वयं विद्यते। ते एव प्रसूतिभाजः प्रसवं भजन्ते इत्यर्थः। अर्थात् मिथुनीभूय सन्तानकारिणः इत्यर्थः। सर्गस्य सृष्टेः मातापितृत्वेन यौ खलु अवगम्येते तौ तावत् तवैव आत्मभागौ स्मृतौ इत्यर्थः। सर्गस्य पितरौ सृष्टेः पितरौ पिता च माता च पितरौ मातापितृरूपिणौ यौ खलु स्त्रीपुरुषौ ज्ञायेते तौ तावत् तवैव आत्मभागौ भवतः इत्यर्थः। तादृशाय परब्रह्मणे तादृशाय ब्रह्मणे अस्माकं प्रणामः भवतु इति कालिदासस्य अभिप्रायः। द्विधा कृत्वात्मनो देहम् अर्धेन पुरुषोऽभवत् अर्धेन नारी तस्यान्तु विराजमसृजत् प्रभुः इति मनुस्मृतिः। शास्त्रेषु दर्शनेषु बहुधा सृष्टिप्रक्रिया उक्ता विद्यते। तेषां प्रक्रियाणां समवायः एकत्र कर्तुम् असम्भवप्राय एव। तथापि काचन प्रक्रियाः कैश्चित् कविपुङ्गवैः प्रस्तूयते तत्र कालिदासः अग्रतमः। स खलु महाकविः सृष्टिप्रक्रियाम् अस्मिन् सर्गे प्रस्तौति। अस्तु, एवं ब्रह्मणः सृष्टिकरणे तस्य मूलस्वरूपं यद्विद्यते अर्थात् यस्य भासा सर्वमिदं विभाति इति यदुक्तम् उपनिषदि तद्वत् चतुर्मुखब्रह्मणः अस्तित्वेपि यत्खलु परञ्ज्योतिः कारणं यत्खलु चैतन्यं कारणं तं चैतन्यं स्तुत्वा अग्रे तावत् तस्यैव विशेषणान्तराणि प्रस्तौति। तत्तु श्वः पश्यामः इति उक्त्वा विरमामि। धन्यवादाः।